श्री मुकुन्दमाला। घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने, तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति, भक्तप्रियेति भवलुण्ठनकोविदेति, नाथेति नागशयनेति जगन्निवासेत्यालापनं प्रतिपदं कुरु मे मुकुन्द। जयतु जयतु देवो देवकी नन्दनोऽयम्, जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः, जयतु जयतु मेघश्यामलः कोमलाङ्गो, जयतु जयतु पृथ्वी भारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे, भवन्तमेकान्तमियन्तमर्थम्। अविस्मृतिस्त्वच्चरणारविन्दे, भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः, कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम्। रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुम्, भावे भावे हृदयभवने भावयेयं भवन्तम्। नास्था धर्मे न वसुनिचये नैव कामोपभोगे, यद्यद्भव्यम् भवतु भगवन् पूर्वकर्मानुरूपम्। एतत्प्रार्थ्यम् मम बहुमतम् जन्म जन्मान्तरेऽपि, त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो, नरके वा नरकान्तकप्रकामम्। अवधीरितशारदारविन्दौ, चरणौ ते मरणेऽपि चिन्तयामि। कृष्ण त्वदीयपदपङ्कजपञ्जरान्तम्, अद्यैव मे विशतु मानसराजहंसः। प्राणप्रयाणसमये कफवातपित्तैः, कण्ठावरोधनविधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततम्, मन्दमन्दहसिताननाम्बुजम्। नन्दगोपतनयम् परात्परम्, नारदादिमुनिवृन्दवन्दितम्। करचरणसरोजे कान्तिमन्नेत्रमीने, श्रममुषिभुजवीचि व्याकुले गाधमार्गे। हरिसरसि विगाह्यापीयतेजौ जलौघम्, भवमरुपरिखिन्नः खेदमद्य त्यजामि। सरसिजनयने सशङ्खचक्रे, मुरभिदिमा विरमस्व चित्तरन्तुम्। सुखतरमपरम् न जातु जाने, हरिचरणस्मरणामृतेन तुल्यम्। माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरम् यातनाः, नामीनः प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः। आलस्यम् व्यपनीय भक्तिसुलभम् ध्यायस्व नारायणम्, लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः। भवजलधिगतानाम् द्वन्द्ववाताहतानाम्, सुतद्दुहितृक्कळत्रत्राणभारार्दितानाम्। विषमविषयतो ये मज्जतामप्लवानाम्, भवतु शरणमेको विष्णुपोतो नराणाम्। भवजलधिमगाधम् दुस्तरम् निस्तरेयम्, कथमहमिति चेतो मास्मगाः कातरत्वम्। सरसिजदृशि देवे तावकी भक्तिरेका, नरकभिधि निषण्णात् तारयिष्यत्यवश्यम्। तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले,
दारावर्ते तनयसहजग्राहसङ्घाकुले च संसाराख्ये महति जलधौ मज्जताम् नस्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावम् प्रयच्छ माद्राक्षम् क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषम् श्राव्यबन्धम् तव चरितमपास्यान्यदाख्यानजातम् मा स्मार्षम् माधव त्वामपि भुवनपते चेतसा पन्नुवानान् मा भुवम् त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवम् मुररिपुम् चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युतकथा श्रोत्रद्वयत्वम् शृणो कृष्णम् लोकयलोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीम् मूर्धन्नमाधोक्षजम् हे लोकाः शृणुत प्रसूति मरणव्याधेश्चिकित्सामि माम् योगज्ञाः समुदाहरन्ति मुनयो याम् याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतम् कृष्णाख्यमापीयताम् तत्पीतम् परमौषधम् वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमम् हितम् शृणुत वो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलम् सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रम् सप्रणवम् प्रणामसहितम् प्रावर्तयध्वम् मुहुः पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो नलः तेजो निःश्वसनम् मरुत्तनुतरम् रन्ध्रम् सुसूक्ष्मम् नभः क्षुद्रारुद्रपितामह प्रभृतयः कीटा समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयने नोद्गीर्णबाष्पाम्बुना नित्यम् त्वच्चरणारविन्दयुगळध्यानामृतास्वादिना अस्माकम् सरसीरुहाक्ष सततम् सम्पद्यताम् जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्रकरुणापारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परम् जानामि न त्वाम् विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जन्मसाफल्यमन्त्रम् व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधम् त्रिजगताम् सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम्
श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्णदिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् मेदच्छेदफलानिपूर्तविधयः सर्वे हुतम् भस्मनि तीर्थानामवगाहनानि च गजस्नानम् विना यत्पदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः श्रीमन्नामप्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितम् पापिनोऽपि हा नः पूर्वम् वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तम् गर्भवासादिदुःखम् मज्जन्मनः फलमिदम् मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति माम् स्मरलोकनाथ नाथेनः पुरुषोत्तमे त्रिजगताम् एकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यम् कञ्चित् पुरुषाधमम् कतिपयग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराका वयम् मदनपरिहरस्थितिम् मदीये मनसि मुकुन्दपदारविन्दधाम्नि हरनयनकृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमम् मुरारेः तत्त्वम् ब्रुवाणानि परम् परस्मात् मधुक्षरन्तीव सताम् फलानि प्रावर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायणगोचराणि इदम् शरीरम् परिणामपेशलम् पतत्यवश्यम् श्लथसन्धिजर्जरम् किमौषधेः क्लिश्यसि मूढदुर्मते निरामयम् कृष्णरसायनम् पिब दारावारा करवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलम् तावकी देवकी ते माता मित्रम् बलरिपुसुतस्त्वय्यतोऽन्यन्यजाने कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णम् नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहिताः कृष्णाय तुभ्यम् नमः कृष्णादेव समुत्थितम् जगदिदम् कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलम् हे कृष्ण रक्षस्व माम् तत्त्वम् प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपाम् परमकारुणिकः किल त्वम् संसारसागरनिमग्नमनन्तदीनम् उद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायणपादपङ्कजम् करोमि नारायणपूजनम् सदा वदामि नारायणनाम निर्मलम् स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्ष हरे मुरारे अनन्तवैकुण्ठमुकुन्द कृष्ण गोविन्द दामोदर माधवेति वक्तुम् समर्थोऽपि न वक्ति कश्चित् अहो जनानाम् व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततम् व्यवस्थितम् समाहितानाम् सतताभयप्रदम् ते यान्ति सिद्धिम् परमाम् च वैष्णवीम् क्षीरसागरतरङ्गशीकरासारतारकितचारुमूर्तये भोगिभोगशयनीयशायिने
माधवाय मधुविद्विषे नमः क्षीरसागरतरङ्गशीकरासारतारकितचारुमूर्तये भोगिभोगशयनीयशायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूताम् तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिर्यम् कुलशेखरेण यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूताम् तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिर्यम् कुलशेखरेण